सर्वेषां नमस्कारः। वयम् आरम्भं कुर्मः। संस्कृतपठनम् आरम्भं कुर्मः। अद्य 15तमं श्लोकं पठामः। 15तमं श्लोकम्। ततो दशाननाल्पीडामजस्तस्मै न्यवेदयत् तच्छ्रुत्वोवाचधातारं परिषयन् विष्ठरस्रवा। ततः प्रथमं किं करणीयम्? अस्माभिः पदच्छेदः। ततः दशाननात् पीडाम् अजः तस्मै न्यवेदयत् तद् श्रुत्वा उवाच धातारं हर्षयन् विष्टरस्रवाः। ततः इत्युक्ते वयं जानीमः, सर्वे जानन्ति, जानन्ति किल? तस्मिलन्तम् अव्ययम्। अनन्तरं दशाननात् तद् कथं भवति? दशाननशब्दः कः करोति? दशाननशब्दः आनन, आननौ, आननाः एवं पर्याप्तम्। दशानन, दशाननौ, दशाननाः। हे दशानन, हे दशाननौ, हे दशाननाः। दशाननं, दशाननौ, दशाननाः, दशाननान्। दशाननेन, दशाननेभ्यां, दशाननैः, दशाननेन, दशाननाय, दशाननाभ्यां, दशाननेभ्यः, दशाननाद्, दशाननाभ्यां, दशाननेभ्यः। पञ्चमी। दशाननस्य, दशाननयोः, दशाननयोः, दशाननेषां, दशानने, दशाननयोः, दशाननासु। अस्तु। दशाननात् अकारान्तः पुल्लिङ्गः, पञ्चमी एकवचनं। दशाननात्, दशाननः इत्युक्ते रावणः, दशाननात् इत्युक्ते पञ्चमी अर्थम्। पञ्चमी अर्थः कः? അതിങ്കൽ നിന്ന് താളെന്നും ഹേതുവായിട്ട് പഞ്ചമി. പീഡാം, अनन्तरं पीडां, पीडाम् इत्युक्ते पीडाम् आकारान्त स्त्रीलिङ्गम् अस्ति। कोऽपि करोति वा? तद् पारायणं करोति वा? पठन्ति वा? पीडाम्। अस्तु, करोतु करोतु। आकारान्त स्त्रीलिङ्ग पीडाशब्दः। पीडा, पीडे, पीडाः। हे पीडे, हे पीडे, हे पीडाः। पीडां, पीडे, पीडाः। पीडया, पीडाभ्यां, पीडाभिः। पीडायै, पीडाभ्यां, पीडाभ्यः। पीडायाः, पीडाभ्यां, पीडाभ्यः। पीडायाः, पीडयोः, पीडानां। पीडायां, पीडयोः, पीडासु। अस्तु, समीचीनम्।
पीडाम् आकारान्त स्त्रीलिङ्ग द्वितीय एकवचनम् अस्तु अनन्तरम् अजः जानन्ति किल सर्वे अकारान्त पुल्लिङ्ग प्रथम अजस् अन्यः य कोऽपि करोति वा अजशब्दम् अजशब्दः अजः अजौ एव अजाः अजः अजौ अजाः करोति कः करोति अजशब्दम् अस्तु ते अज ते अजौ ते अजाः अजेन अजाभ्याम् अजाभ्यः अजेन अजाभ्याम् अजा अजेन अजाभ्याम् अजाभिः अजैः अजैः तेन अजाभ्याम् अजैः अजाय अजाभ्याम् अजेभ्यः अजय अजा अजात् अजाभ्याम् अजेभ्यः अजस्य अजयो अजानाम् अजे अजयो अजेषु अस्तु समीचीनम् अजः अकारान्त पुल्लिङ्ग प्रथम एकवचनम् अनन्तरं तस्मै तद् तच्छब्दरूपम् अस्ति तच्छब्दं पुल्लिङ्ग अस्ति सः तौ ते जानन्ति किल करोति वा करोतु पठन्तु पठन्तु पारायणं कुर्वन्तु सतौ ते सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु अस्तु समीचीनं तस्मै तच्छब्दं लिङ्गं चतुर्थी एकवचनम् अनन्तरं क्रियापदम् अस्ति न्यवेदयत् न्यवेदयत् इत्युक्ते नि अवेदयत् न्यवेदयत् अवेदयत् इति रूपं वेद् इति धातु तस्य धातु तत्र लङ् रूपं वेदयति अवेदयत् अवेदयत् अभवत् तत् अवेदयत् अवेदयताम् अवेदयन् अवेदय अवेदयतम् अवेदयत अवेदयम् अवेदयाव अवेदयाम इति उपसर्गः नि अवेदयत् एवम् अवेदयत् विद् धातु लङ् परस्मैपदी प्रथमपुरुषन् एकवचनम् इदानीं भवन्तः अस्तु अवेदयत् विद् धातु लङ् परस्मैपदी प्रथमपुरुषन् एकवचनम् अनन्तरं तस्य अर्थः अरीचु इत्यर्थः तद् इत्युक्ते तद्
तच्छब्दः अस्ति, तच्छब्दरूपमस्ति, तत्र नपुंसकलिङ्गरूपमस्ति। तद् भवन्तः पठितं वा? तद् ते तानि पठितं वा? तत्र नपुंसकलिङ्गे प्रथम द्वितीय एव भेदः, अन्यत् सर्वं तृतीया आरभ्य पुल्लिङ्गसमानमस्ति। तत्रापि प्रथमा द्वितीया अपि समानं। तद् ते तानि, तद् ते तानि। प्रथमा द्वितीया अपि एवमस्ति। तद् ते तानि। प्रथमा द्वितीया अपि तद् ते तानि। अनन्तरं तेन ताभ्यां तैः तस्मै ताभ्याम् इदानीम् उक्तं तदेव। तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु। अत्र तद् इत्युक्ते तच्छब्दं नपुंसकलिङ्गं द्वितीया एकवचनम् अस्ति, द्वितीया अस्ति। तद् सन्दर्भानुसारेण सन्दर्भम् अनुसृत्य ज्ञातव्यम्। तत्र प्रथमा वा आवश्यकम् आवश्यकी, द्वितीया वा आवश्यकी इति ज्ञात्वा करणीयम्। प्रायशः तत्र प्रथमा, प्रायशः द्वितीया। अत्र अस्मिन् सन्दर्भे तद् इति द्वितीया एव भवितव्यम् एव आवश्यकी। अतः तद् इत्युक्ते तच्छब्दं नपुंसकलिङ्गं द्वितीया एकवचनम्। अनन्तरपदं श्रुत्वा, तद् श्रुत्वा, श्रुत्वा सर्वे जानन्ति किल? श्रुत्वा इत्युक्ते किम्? केटिट् केटिट् केटिट्, तद् केटिट् सत्यं। तद् किम् अस्ति? क्रियापदं वा नामपदं वा अव्ययं वा? कृत्वान्तमव्ययं, सत्यं। समीचीनं समीचीनं, कृत्वान्तमव्ययम् अस्ति। अनन्तरपदम् उवाच, उवाच इत्युक्ते क्रियापदम् अस्ति। तद् ब्रूञ् इति धातु। ब्रूञ् व्यक्तायां वाचि, ब्रूञ्। तत्र लिट् रूपम् अस्ति। तद् पठामः। तद् परस्मैपदी अस्ति, आत्मनेपदम् अपि अत्र अस्ति। तद् एकवारम् अहं पारायणं करोमि। उवाच, ऊचतु, ऊचु, ऊचिथ, ऊचथु, ऊचा, उवाच, ऊचिव, ऊचिम। उवाच उवच इत्यपि अस्ति इति चिन्तयामि। तद् परस्मैपदी। आत्मनेपदौ ऊचे, ऊचाते, ऊचिरे, ऊचिषे, ऊचाथे, ऊचिध्वे, ऊचे, ऊचिवहे, ऊचिमहे। अस्तु, त्रयः जनाः तद् पारायणं कुर्वन्तु। त्रयः जनाः। यूञ् धातु। उवाच, ऊजतु, ऊजु, ऊजिथ, ऊजधु, ऊजा, उवाच, उवच, ऊचिव, ऊचिम। अस्तु, अनन्तरम् आत्मनेपदी। तदपि करोतु हितेश, तदपि करोतु। आत्मनेपदी अपि पारायणं करोतु।
हितेश तदपि पारायणं करोतु। ऊचे ऊचाते। आत्मनेपदी ऊचे ऊचाते ऊचिरे ऊचिषे ऊचाथे ऊचित्वे ऊचे ऊचिवहे उचिमहे। अस्तु। अनन्तरं वाच लिट् परस् चतु ऊचु ऊचित्थ ऊचथु ऊच वाच वच ऊचिव ऊचिम। आत्मनेपदी ऊचे ऊचाते ऊचिरे ऊचिषे ऊचाथे ऊजिध्वे ऊचे ऊजिवहे ऊजिमहे। अस्तु समीचीनम्। अनन्तरं लिट् वर्तमानम् एकस्यापि लिट् वर्तमान ऊच ऊच ഊജാതല്ലേ ഊച്ച എന്താ ധാതുവിന്റെ പേരെന്ത് ഊച്ചിത ബ്രൂഞ്ഞ് ധാതു ബ്രൂജ് ബ്രൂജ് ധാതു ബ്രൂഞ്ഞ് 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 ധാതു ഉവാച ഊചതു ഊചുഹു ഊചിഥ ഊചിഥു ഊജ ഊജാച ഊവാച ഉവച ഊവി ഊജിവ ഊജിമ। ആത്മനേപതി ഊജേ ഊജാതെ ഊജി ഊജിരേ ഊജിഷേ ഊജാഥേ ഊജിധ്വേ ഊജേ ഊജിവഹേ ഊജിമഹേ। अस्तु अस्तु समीचीनम्। अस्तु इदानीं तद् समाप्तम्। अनन्तरम् उवाच इत्युक्ते ब्रूञ् धातु लिट् परस्मैपदी प्रथमपुरुषन् एकवचनम्। अनन्तरपदं धातारं धातारं तद् ऋकारान्तरूपम् अस्ति। पितृशब्दं तथा धाता धातारौ धातारः हे धाता हे धातारौ हे धातारः एवं करोति वा? करोतु करोतु। धातृशब्दं करोतु पारायणं करोतु। ऋकारान्तरूपं ऋकारान्त पुल्लिङ्गरूपं भ्राता भ्रातारौ भ्रातारः तथा अस्ति। ऋकारान्त शब्द भ्राता भ्रातरौ भ्रातरः हे भ्राता हे भ्रातरौ तथा अस्ति। तद् करोतु करोतु तद् करोतु। हे हे भ्राताः हे भ्रातरौ हे भ्रातरौ हे भ्रातरः भ्रातरं भ्रातरौ भ्रातॄन् भात्रा भातृभ्यां भातृभिः भात्रे भातृभ्यां भातृभिः भातु भातृभ्यां भातुर्भ्यः भातुः भात्रो भातृणां भातरी भात्रोः भातृषु। अस्तु एकः अपि करोति वा? धातुशब्दं ഞാനിത് നോക്കട്ടെ പറ്റുമോ? अस्तु अस्तु നോക്കി വായിക്കാം. ധാത ധാതരൗ ധാതര धाता धातारु धातारु ഓ ധാത ധാതാരൗ ധാതര ധാതര ധാത धातार ധാതര ധാതാര ഹേ
हे धा हे धाता हे धातारौ हे धातारा धातारं धातारौ धातॄन् धात्रा धातृभ्यां धातृभिः धात्रे धातृभ्यां धातृभ्यः धातु धातृभ्यां धातृभ्यः धातु धात्रोः धातॄणां धातरि धात्रोः धातृषु. अस्तु ഹരിയേട്ട समीचीनं ഋകാരാൻ പിതരൗ എന്നല്ലേ പറയണേ, അപ്പൊ അതുപോലെ ധാതരൗ എന്നല്ലേ പറയാ? പിതൃശബ്ദം പിതാ പിതരौ, धातृशब्दं धाता धातारौ, भ्रातृशब्दं भ्राता भ्रातारौ. तत्र भेदः अस्ति, कर्ता कर्तारौ कर्तारा. केषाञ्चन शब्दानाम् एवं दीर्घं भवति, तद् पठित्वा ज्ञातुं शक्यते. धातारं ऋकारान्त पुल्लिङ्ग द्वितीया एकवचनम्. अनन्तरं हर्षयन् हर्षयन्, तद् तकारान्तरूपम् अस्ति. भवन् भवन्तौ भवन्तः भवान् एवं. तद् पठितं वा? अहं न स्मरामि. अस्तु, करोति वा? हर्षयन् हर्षयन्तौ हर्षयन्तः, हे हर्षयन् हे हर्षयन्तौ हे हर्षयन्तः, हर्षयन्तं हर्षयन्तौ हर्षयतः हर्षयता हर्षय. शृणोति वा? शृणोति वा? हर्षयत् शृणोति वा मया? हर्षयता हर्षयद्भ्यां हर्षयद्भिः हर्षयते हर्षयद्भ्यां हर्षयद्भ्यः हर्षयतः हर्षयद्भ्यां हर्षयद्भ्यः हर्षयतः हर्षयतोः हर्षयतां हर्षयति हर्षयतोः हर्षयत्सु. हर्षयन् सकारान्त पुल्लिङ्ग प्रथमा एकवचनं. यः कोऽपि पारायणं करोति वा? करोतु करोतु. तकारान्त पुल्लिङ्ग हर्षयत् शब्दः. हर्षयन् हर्षवन्तौ हर्षवन्तः, हर्षयन्तौ हर्षयन् हर्षयन्तौ हर्षयन्तः, हे हर्षयन् हे हर्षयन्तौ हे हर्षयन्तः, हर्षयन्तं हर्षयन्तौ हर्षयतः, हर्षयत हर्षयद्भ्यां हर्षयद्भिः, हर्षयते हर्षयद्भ्यां हर्षयद्भ्यः, हर्षयतः हर्षयद्भ्यां हर्षयद्भ्यः, हर्षयतः हर्षयतोः हर्षयतां, हर्षयति हर्षयतोः हर्षयत्सु. सत्यं, समीचीनं समीचीनं. हर्षयन्. अनन्तरं विष्टरस्रवाः. विष्टरस्रवाः इत्युक्ते सकारान्तरूपम् अस्ति. सकारान्तरूपं पठितवन्तः. वेधाः वेधसौ वेधसः, विस्रवाः विस्रवसौ विस्रवसः पठितवन्तः. तथा अस्ति विष्टरस्रवाः विष्टरस्रवसौ विष्टरस्रवसः. पारायणं करोति वा? शक्यते किल? शक्यते? सकारान्तं पुल्लिङ्गं सकारान्त सकारान्त
സകാരാന്തല്ലേ? നിഷ്ടരശ്രവാः സകാരമുണ്ട്, നിഷ്ടരശ്രവ സകാരാന്തം. സക हम पठामि वा? करोतु, करोतु. विश्रवस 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 विश्रवसौ विश्रव विश्रवाः विश्रवस विष्टरस् अत्र अत्र विष्टरस्रवाः विष्टरस्रवसौ विष्टरस्रवसः इष्टरश्रव इष्टरश्रवौ इष्टरसा हे इष्टवश ये इष्टवर्जसौ हे इष्टवर्जसा इष्टवर्जसं इष्टवर्जसौ इष्टवर्चसः विट्टसौ इष्टवर्चसा विट्टसाभ्याम् अस्तु. तत्र एकः विषयं कुर्वन्तु. विष्टरस्रवः अत्र ष्टा इति मास्तु, शेषम् अष्टार्य इति त्यक्त्वा अन्यद् विस्रवाः इति शब्दं करोतु. विश्रव विश्रवस विश्रवा विश्रवसौ विश्रवसा हे विश्रवा हे विश्रवसौ हे विश्रवसा विश्रवसं विश्रवसौ विश्रवसा विश्रवसा विश्रवा विश्रवाभ्यां विस्रवोभ्यां विश्रवोभ्यां विश्रवोभिः विश्रवसे विश्रवोभ्यां विश्रवोभ्यां विश्रवसा विश्रवभ्यां विश्रवरोभ्यां विश्रवसः विश्रवसो विश्रवसां विश्रवसि विश्रवसो विश्रवसु और विश्रवस्सु. अस्तु, समीचीनं समीचीनं. विष्टरस्रवाः विष्टरस्रवा इत्युक्ते तस्य अर्थः महाविष्णु इति अर्थः. महाविष्णु. अनन्तरं किं करणीयम्? अत्र अन्वयं करणीयम्. अन्वयं क्रियापदद्वयम् अस्ति. प्रथमं न्यवेदयत् इति क्रियापदं. न्यवेदयत्, न्यवेदनं, निवेदनं समर्पिക്കുക. तथा एव ന്യവേദയത് ഇത്യസ്യ അർത്ഥः അറിയിച്ചു, ഉണർത്തിച്ചു എന്നൊക്കെയുള്ള അർത്ഥം. ഉണർത്തിച്ചു അല്ലെങ്കിൽ പറഞ്ഞു, അറിയിച്ചു. അറിയിച്ചു എന്നാണ് ശരിക്കുള്ള പദം. വേദ് വിത് എന്നൊക്കെയുള്ള വാക്കിന് അറിയുക എന്നുള്ള അർത്ഥമാണ്. അപ്പോൾ അറിയിച്ചു. ന്യവേദയത് അറിയിച്ചു. ക ന്യവേദയത് അജഃ ന്യവേദയത് अजः. अजः इत्युक्ते कः? अजः इत्युक्ते ब्रह्मा. ब्रह्मा. अजः न्यवेदयत्, ब्रह्मा न्यवेदयत्. अजः कं प्रति न्यवेदयत्, तदेव तस्मै कस्मै न्यवेदयत्. ആർക്കായിക്കൊണ്ട് ന്യവേദയത്, ആരോട് പറഞ്ഞു എന്നുള്ളതിനാണ് കസ്മൈ എന്നാ ചോദിക്കുക. നിവേദയത ആയതുകൊണ്ടാണ് ആയിക്കൊണ്ട് എന്നുള്ള രൂപം. തസ്മൈ തസ്മൈ കസ്മൈ ന്യവേദയത് തസ്മൈ ന്യവേദയത്. അജ തസ്മൈ ന്യവേദയത്. അജ കാം തസ്മൈ നിവേദയത്. എന്തിനെയാണ് തസ്മൈ നിവേദയത്? പീഡാം. പീഡാം. अज पीडां तस्मै निवेदयत्. कुतः पीडां? दशाननात् पीडां. दशाननात्, दशाननल तस्मात्, ദശാനനിൽ നിന്ന്, അതിങ്കൽ നിന്ന്. അപ്പോൾ ദശാനനൻ രാവണൻ, രാവണനിൽ നിന്ന് ഉള്ളതായ പീഡാം अज तस्मै निवेदयत्. तथा दशाननात् पीडाम् अज तस्मै निवेदयत्. तथा एव कर्तुं शक्यते. तथा अनन्तरं दशाननात् पीडाम् अज तस्मै निवेदयत्. तत्र परिवर्तनं करणीयं नास्ति. तथा एव वक्तुं शक्यते. परिवर्तनं कर्तुमपि शक्यते. अज
ततः अजः दशाननात् पीडां तस्मै निवेदयत् तदपि समीचीनं पुनः ഈ അജഹയ്ക്ക് ആടുന്നുണ്ടല്ലേ अजः इत्यस्य अनेक अर्थाः सन्ति अजः इत्युक्ते जननं नास्ति इति तत्कारणेन महा इत्यर्थः तत्कारणेन सः स्वयं जातः स्वयंभू तत्कारणेन अजः इति नाम जननं नास्ति स्वयंभूजातः स्वयंभूश्च विरानन अजः तद् श्रुत्वा तद् श्रुत्वा तद् श्रुत्वा अद् श्रुत्वा केटिट् तद् श्रुत्वा विष्टरस्रवाः विष्टरस्रवा इत्युक्ते महाविष्णु धातारं हर्षयन् धाता इत्युक्ते ब्रह्मा ब्रह्माविने धातारं धाताविने ब्रह्माविने हर्षयन् हर्षम् इत्युक्ते സന്തോഷം സന്തോഷയൻ എന്ന് പറയുമ്പോൾ സന്തോഷിപ്പിക്കുന്നവനായിക്കൊണ്ട് ഉവാച പറഞ്ഞു അത്ര കിം ജാതം ബ്രഹ്മാ മഹാവിഷ്ണും പ്രതി ദശാനനാത് ജാതാം പീഡാം തത് ശ്രുത്വാ മഹാവിഷ്ണു ബ്രഹ്മാണം സന്തോഷപൂർവകം ഉവാച ഇത്യർത്ഥഃ തതഃ ദശാനനാത് പീഡാം അജഃ തസ്मै ന്യവേദയത് തത് സ്ത്വാ വിഷ്ടരസ്രവാः ധാതാരം ഹർഷയൻ ഉവാച അർത്ഥः सम्यक् ज्ञातः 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 अत्र दशाननात् विग्रहः कर्तुं शक्यते दश आननानि सः दश दश आननानि ആനൻ മുഖങ്ങൾ യാതൊരുവനാണോ സഹ ആണ് തസ്മാത് ദശാനനാത് നാസ്തി ഇത് അജയ് तस्मै न्यवेदयति प्लस अवेदयत् नी अधिकम अवेदयत् नी वर्गः अवेदयत् इति क्रिया विद्युत् विद्युत् धातु अनन्तरं तत्त्वा तत्र पदं कर्तुं कथं तत्त्वा तत्र श्रुत्वा ओ आगच्छति श्रुत्वा तत्र आ उ आ उ ओ सूत्राणि उत्तमम् एवमस्ति वा तत् श्रुत्वा उवाच
विष्टः इत्युक्ते ब्रह्मा ततो दशाननाम् अजस्मै तच्छ्रुत्वोवाचधातारं हर्षयन् विष्टरस्रवा श्लोकं पारायणं कुर्वन्ति वा वा चत्वारः जनाः करोति वा ततो दशाननाल् पीडामजस्तस्मै निवेदयत् तच्छ्रुत्वोवाच दातारं हर्षयन् विष्टरश्रवा ततो दशाननात् पीडाम् अजस्तस्मै न्यवेदयत् तच्छ्रुत्वोवाच धातारं हर्षयन् विष्टरस्रवा करोति वा ततो दशाननात् पीडामजस्तस्मै न्यवेदयत् तच्छ्रुत्वोवाच धातारं हर्षयन् विष्टरस्रवा अज इत्युक्ते न जायते इति अजः इत्युक्ते इत्यर्थः अस्ति इत्यर्थः अस्ति ब्रह्मा इत्यर्थः अस्ति विष्णु इति अर्थः अस्ति अजाः इति श्रीरामस्य पिता दशरथः दशरथस्य पिता कः दशरथस्य पिता वा अजः अस्ति पिता वा पितामहः वा अजः न दशरथस्य पिता अजः अनन्तरं किं वक्तुमस्ति यः कोऽपि संशयः अस्ति यत् किमपि वक्तुमस्ति അവേദയല്ലേ ന്യവേദയൽ അപ്പൊ നീന്നൊരു ഉപസർഗമായിട്ടല്ലേ എങ്ങനെ അതെ അതെ അപ്പൊ അതിന്റെ അർത്ഥം എന്താ ശരിക്കും നീ നിശേഷേണ